सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चित् महाराजः आसीत्। सः धर्मबुद्धिः सुशीलः च। दानविषये अतीव आसक्तिः तस्य। ये तस्य समीपं साहाय्यं प्राप्तुं गच्छन्ति ते कदापि रिक्तहस्तेन नैव प्रतिगच्छन्ति स्म। तस्य प्रासादे अन्नदानं सदा प्रचलति स्म। सहस्राधिकाः जनाः तत्र आगत्य भोजनं कृत्वा सन्तृप्त्या गच्छन्ति स्म। एकदा महाराजः चिन्तितवान्, दाने मम समानः कोऽपि नास्ति इति। एवं चिन्तयतः तस्य मनसि तद्विषये अहङ्कारः अपि प्रवृद्धः। कस्मिंश्चित् दिने सः भोजनशालायाः पुरतः स्थित्वा भोजनं कृत्वा बहिः आगच्छन्तम् एकैकम् आहूय, किं भोः, आतृप्तिभोजनं कृतं किम्? अस्य कार्यस्य कृते भवान् मां स्मरति किम्? इति पृष्टवान्। तेषु एकैकः अपि, महती तृप्तिः प्राप्ता महाराज, वयं न केवलम् अस्मिन् जन्मनि अपि तु जन्मान्तरेऽपि भवन्तं स्मरिष्यामः। एतादृशः महादाता अन्यः को वा अस्ति इति प्रशंसाम् अकरोत्। अन्ते कश्चन सन्यासी भोजनं समाप्य बहिः आगतवान्। तम् अपि पृष्टवान् महाराजः। सः सन्यासी उक्तवान्, सद्यः अहं तृप्तः अस्मि, परन्तु अहम् आदौ इतोपि महत्तरं दानं कृतवन्तं स्मृत्वा अनन्तरं भवन्तं स्मरिष्यामि इति। महाराजः आश्चर्येण पृष्टवान्, अनेकेभ्यः मासेभ्यः मया अन्नदानं क्रियमाणम् अस्ति। अन्यविधानि दानकार्याणि तु क्रियमाणानि सन्ति एव। एवं सति मदपेक्षया दाता को वा अस्ति इति। तदा सन्यासी उक्तवान्, अस्ति एव इति। कः सः? कथयतु, किं नाम तस्य? इति महाराजः कुतूहलेन पृष्टवान्। सन्यासी शान्तस्वरेण उक्तवान्, अस्माकं शरीरं, प्राणाः, वायुः, सस्यानि, वृक्षाः, फलानि, जलम् इत्यादीनि सर्वाणि सः भगवान् दानरूपेण अस्मभ्यं दत्तवान्। एतेषाम् आधारेण उपयोगेन च एव वयं जीवामः। तस्य दानस्य तुलनायां भवतः दानं तु न तथा महत्, भवान् अपि न तथा महान्। अतः सदा तस्य भगवतः स्मरणमेव अस्माकम् आद्यं कर्तव्यम्। अतः अहं तु सर्वदा महाधातुः तस्य स्मरणमेव आदौ करोमि इति। सन्यासिनः उत्तरं श्रुतवतः महाराजस्य अहङ्कारः नष्टः अभवत्। सः तस्य पादौ गृहीत्वा क्षमां याचितवान्। पुनः कदापि सः दानविषये गर्वं न प्रदर्शितवान्।